इयं आकाशवाणी संप्रति वार्ताः श्रूयन्ताम्। प्रवाचकः ललित मोहनः तिवारी। आदौ मुख्य वार्ताः। वित्तमंत्री निर्मला सीतारमणः अद्य नवदिल्ल्यां आयोजितायां सभायां सार्वजनिक क्षेत्रस्य वित्तकोषाणां कार्यप्रदर्शनस्य समीक्षां कृतवती। विदेशमंत्री डॉक्टर सुब्रमण्यम जयशंकरः अद्य नवदिल्ल्यां नेपालस्य विदेशमंत्रिणा डॉक्टर आरजू राणा देवबावर्यया सह परिचर्चां करिष्यति। राजधान्यां कोलकातायां एका प्रशिक्षु चिकित्सकया सह कथित दुष्कर्म हत्यायाः च विरुद्धं अद्य राजधान्यां नवदिल्ल्यां आवासीय चिकित्सकैः छात्रैश्च विरोध प्रदर्शनानि विहितानि। केन्द्रशासित प्रदेश जम्मू कश्मीरस्य विधानसभायाः मतदानस्य प्रथम चरणीया अधिसूचना श्वः प्रख्यापयिष्यते। अपि च अद्य रक्षाबंधनस्य पावने अवसरे राष्ट्रपतिः द्रौपदी मुर्मुः, उपराष्ट्रपतिः जगदीप धनखड़, प्रधानमंत्री श्री नरेन्द्र मोदी च देशवासिभ्यः शुभकामनाः प्रदत्तवन्तः। प्रियः श्रोतारः, अद्य विश्व संस्कृत दिवसः अस्ति। आकाशवाणी पक्षतः सर्वेषां श्रोतॄणां कृते विश्व संस्कृत दिवसस्य भूरिशः शुभकामनाः। अथ वार्ताः विस्तरेण। केन्द्रीय वित्तमंत्री निर्मला सीतारमणः अद्य नवदिल्ल्यां आयोजितायां सभायां सार्वजनिक क्षेत्रस्य वित्तकोषाणां कार्यप्रदर्शनस्य समीक्षां कृतवती। अस्यां सभायां वित्तीय सेवा विभागस्य सचिवः डॉक्टर विवेक जोशी, सार्वजनिक क्षेत्रस्य वित्तकोषाणां प्रवर्धन निदेशकः एवं मुख्य कार्यकारी अधिकारी अथ च अन्ये वरिष्ठ अधिकारिणः उपस्थिताः आसन्। सत्रे सीतारामन वर्या निक्षेप वृद्धेः, ऋण निक्षेप अनुपातस्य, संपत्ति गुणवत्तायाः च समीक्षां कृतवती। अस्मिन् अवसरे वित्तमंत्री प्रधानमंत्री आवास योजना, प्रधानमंत्री सूर्यगृह योजना, प्रधानमंत्री विश्वकर्मा योजना इत्यादीनां सर्वकारी उपक्रमानां च अंतर्गतं सार्वजनिक क्षेत्रस्य वित्तकोषाणां कार्यप्रदर्शनस्य मूल्यांकनम् अपि कृतवती। अवधेयं यत् मोदी सर्वकारस्य तृतीय कार्यकालस्य वित्तमंत्री पदग्रहणानन्तरं सीतारामन महोदयायाः एषा प्रथमा वित्तकोष समीक्षा वर्तते। विदेशमंत्री डॉक्टर सुब्रमण्यम जयशंकरः अद्य नवदिल्ल्यां नेपालस्य विदेशमंत्रिणा डॉक्टर आरजू राणा देवबावर्यया सह परिचर्चां करिष्यति। डॉक्टर देवबा पंचदिवसीय यात्रार्थं ह्यः नवदिल्लीं संप्राप्ता। विदेशमंत्रालयेन एकस्मिन् वक्तव्ये प्रतिपादितं यत् यात्रेयं भारत नेपालयोः मध्ये उच्चस्तरीयायाः परिचर्चायाः परम्परानुकूला वर्तते। इयं यात्रा उभयोः पक्षयोः द्विपक्षीय सहयोगस्य प्रगतये, समीक्षायै च परिचर्चार्थम् अवसरं प्रदास्यति। अनया यात्रया उभयोः पक्षयोः सम्बन्धाः सुदृढाः भविष्यन्ति। राजधान्यां कोलकातायाम् एका प्रशिक्षु चिकित्सकया सह कथित दुष्कर्म हत्यायाः च विरुद्धम् अद्य राजधान्यां नवदिल्ल्याम् आवासीय चिकित्सकैः छात्रैश्च विरोध प्रदर्शनानि विहितानि। अखिल भारतीय आयुर्विज्ञान संस्थानं, सफदरजंग चिकित्सालयः, मौलाना आजाद चिकित्सकीय महाविद्यालयः, उत्तरीय रेल केंद्रीय चिकित्सालयं समेत्य अन्य संस्थानां चिकित्सकैः नवदिल्लीस्थ निर्माण भवनस्य समीपे विरोध प्रदर्शनानि विहितानि। अस्मिन् प्रकरणे एभिः चिकित्सकैः न्यायस्य याचना अपि विहिता। एते चिकित्सकानां स्वास्थ्यकर्मिणां च सुरक्षायै सुरक्षा अधिनियमस्यापि याचनां कुर्वन्ति। प्रियाः श्रोतारः, संस्कृतवार्तायाः संस्करणमिदम् इदम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज़ ऑन एआईआर चलदूरभाषीयतन्त्रांशे अपि उपलब्धो भविष्यति। प्रधानमंत्री नरेन्द्र मोदी विश्व संस्कृत दिवसोपलक्ष्ये जनेभ्यः शुभकामनाः प्रदत्तवान्। असौ एकस्मिन् अन्तर्जालीय पटल सन्देशे संस्कृतभाषायाः प्रचारस्य प्रचाराय निरतेभ्यः जनेभ्यः अभिनन्दनानि शुभवचांसि च प्रदत्तवान्। आभारते अद्य रक्षाबन्धनस्य पावनपर्व हर्षोल्लासेन आमान्यते। अस्मिन्नवसरे भगिन्यः स्वभ्रातॄणां मणिबन्धे विविधाः रङ्गयुक्ताः रक्षासूत्राणि बन्धन्ते।
सममेव तेषां समृद्धये स्वास्थ्यलाभाय कल्याणमय जीवनाय च प्रार्थनां कुर्वन्ति। भ्रातरः स्वभगिनीनां रक्षणार्थं सहायतार्थं च वचनानि ददति। अस्मिन् पावने अवसरे राष्ट्रपतिः द्रौपदी मुर्मुः, उपराष्ट्रपतिः जगदीप धनखड़ः, प्रधानमंत्री श्री नरेन्द्र मोदी च देशवासिभ्यः शुभकामनाः प्रदत्तवन्तः। राष्ट्रपतिः अवदत् यत् अयम् उत्सवः भ्रातृभगिन्योः अमूल्यबन्धनस्य उत्सवः वर्तते, यः प्रीत्याः परस्परविश्वासस्य च भावनां सुदृढयति। उपराष्ट्रपतिः उक्तवान् यत् अयम् उत्सवः भ्रातृभगिन्योः पवित्रबन्धनस्य उत्सवः अस्ति। अस्मिन् पावने अवसरे प्रधानमंत्री श्री नरेन्द्र मोदी सर्वेषां कृते सुखसमृद्धेः कामनां कृतवान्। प्रधानमंत्री श्री नरेन्द्र मोदी अद्य महाराजा वीरविक्रमकिशोरमाणिक्यबहादुरवर्यस्य जन्मजयन्त्युत्सवे श्रद्धाकुसुमान् समर्पितवान्। सामाजिकसञ्चालनीय सन्देशे श्रीमोदी त्रिपुरस्य विकासे तस्य अविस्मरणीयां भूमिकां प्रकाशितवान्। श्रीमोदी निर्धनानां दलितानां च सशक्तिकरणाय तस्य योगदानस्य प्रशंसाम् अपि अकरोत्। प्रधानमन्त्रिणा आश्वासनं दत्तं यत् त्रिपुरायाः प्रगते कृते महाराज वीरविक्रमकिशोरस्य दृष्टिं पूर्णं कर्तुं सर्वकारः प्रतिबद्धोऽस्ति। केन्द्रप्रशासनेन मंकी पॉक्स इत्यस्य रोगस्य विषये शीघ्रमेव प्रभावी उपायान् कर्तुम् अपि च निरीक्षणं कर्तुं च राज्येभ्यः निर्देशाः प्रदत्ताः। प्रधानमन्त्रिणः प्रधानसचिवः प्रमोद कुमार मिश्रा यः देशे मंकी पॉक्स इत्यस्य निवारणाय स्वास्थ्योपायानां विषये समीक्षां विहितवान्। प्रधानमंत्री नरेन्द्र मोदी मंकी पॉक्स इत्यस्य स्थितिं ज्ञातुं निरीक्षणं करोति। श्रीमिश्रा मन्त्रालयपक्षतः अमुं रोगमालक्ष्य निरीक्षणं कर्तुं प्रयोगशालानां संवर्धनाय च निर्देशान् प्रदत्तवान्। सम्प्रति निरीक्षणाय 32 प्रयोगशालाः निर्मिताः सज्जिताः च सन्ति। अस्य रोगस्य उपचारात्मक उपायाः व्यापकस्तरे भवितव्याः। ध्यातव्यमस्ति यत् देशे मंकी पॉक्स इत्यनेन कोऽपि जनः रोगग्रस्तः नास्ति। मलेशियायाः प्रधानमंत्री अनवर बिन इब्राहिम अद्यारभ्य त्रिदिवसीया भारतयात्रायाम् अस्ति। प्रधानमन्त्रित्वम् अनवर इब्राहिमस्य एषा प्रथमा यात्रा भविष्यति। विदेशमन्त्रालयेन प्रोक्तं यत् श्री इब्राहिम महोदय श्वः प्रधानमन्त्रिणा नरेन्द्र मोदिना साकं द्विपक्षीयवार्तां करिष्यति। निजयात्रावधौ सः राष्ट्रपतिना द्रौपदी मुर्मुवर्यया विदेशमन्त्रिणा एस जयशङ्करेण च साकं मेलनं करिष्यति। जिम्बाब्वे देशस्य उपराष्ट्रपतिः कॉन्स्टेंटिनो गुवेया डोमिनिक न्याका डजिनो चिवेंगा अद्य नवदिल्ल्यां सम्प्राप्तः। असौ ऊनविंशतितमे CII इति भारत अफ्रीकयोः व्यापार सम्मेलने श्वः भागग्रहणं करिष्यति। विदेशमन्त्रालयस्य प्रवक्ता रणधीर जायसवालः एकस्मिन् अन्तर्जालीय पटल सन्देशे प्रोक्तवान् यत् एकस्मिन् सम्मेलने उभयोः देशयोः सहभागित्वं प्रगाढसम्बन्धान् सबलीकरोति। सप्त्यधिक पद्मपुरस्कार विजेतारः चिकित्सकाः प्रधानमन्त्रिणं श्रीनरेन्द्रमोदिनं प्रति पत्रं विलिख्य आग्रहं कृतवान् यत् श्रीमोदी गतसप्ताहे कोलकाता आर्जीकर वैद्यकीय विद्यालये घटितायाः चिकित्सिकायाः दुष्कर्महत्यायाः विषये व्यक्तिगत हस्तक्षेपं कुर्यात्। अस्मिन् पत्रे ते चिकित्सकाः महिला स्वास्थ्यकर्मिणां महिला चिकित्सकानां सहकर्मिणां च रक्षणे सबलं दत्तवन्तः। कोलकातायां संजाते महिला चिकित्सकया सह कथित दुष्कर्महत्यायाः च प्रकरणे केन्द्रीय अन्वेषण विभागेन वैद्यकीय चिकित्सालयस्य पूर्व प्राचार्येण संदीप घोषेण सह परिपृच्छा करोति। परिपृच्छाया अद्य चतुर्थः दिवसः वर्तते। अस्मिन्नेव क्रमे विपक्षस्य नेता शुभेन्दु अधिकारी प्रोक्तवान् यत् यहि जनैः अनया घटनया सम्बद्ध अन्तर्जालीय पटल सन्देशमालक्ष्य अन्तर्जालीय अपराध विभागेन अपि च राज्य आरक्षिबल विभागेन सूचना प्रपत्राणि प्राप्तानि सन्ति, तेभ्यः जनेभ्यः ते विधेः साहाय्यं प्रदास्यन्ते इति वार्ताः।